नमस्ते रुद्ररूपाय विश्वव्यापिनये च नमः शम्भो महादेव नमस्ते विश्वसाक्षिणे। त्वं शाश्वतः सर्वभूतानामात्मा त्वं परमेश्वरः त्वं प्रभुः सर्वलोकानां त्वं ब्रह्मा त्वं सनातनः। त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्। त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्। कालाग्निरुद्रस्त्वं त्रिपुरान्तकवच नमो नीलकण्ठाय मृत्युञ्जय नमोऽस्तु ते। तं सोममिन्द्रवर्णं पुरुहूतं दिवस्पतिं रुद्रं ज्येष्ठं प्रचेतसं नमामि परमेश्वरम्। आदौ मध्ये तन्ते च सर्वस्यासि प्रभुः शिवः त्वां साक्षात् ब्रह्ममिच्छन्ति वेदाः शाश्वतं परम्। शिवाय विश्वरूपाय शिवाय परमात्मने शिवाय सर्वसाक्षिणे नमश्चण्डाय ते नमः। सत्यं ज्ञानमनन्तं त्वां ब्रह्माणं परमं विभुं शिवं शान्तं जगद्योनिं वन्दे वामनगोचरम्।